कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि या पठे शृणुयादपि यज्ञारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटैश्चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् तेषां हृदयस्थो भगवान् मङ्गलाय तनो हरिः तदैव लग्नं सुदिनं तदैव ताराबलं चन्द्रबलं तदैव विद्याबलं दैवबलं तदैव लक्ष्मीपदयुगमस्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषां देवरस्यानो हृदोऽस्तु जनार्दनः यत्र योगेश्वरा कृष्णो यत्र पार्थो धनुर्धरा तत्र विजयो भूतिर्ध्वारीति मतिर्मम अरण्याश्रियन्तो मां ये जनः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् स्मृति सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं वज्रामि शरणं हरिं सर्वेषां रम्भकारीषु त्रयस्ति भुवनेश्वरः देवादिसन्दुर्नासिद्धिं ब्रह्मेशान जनार्दनः विश्वेशं माधवं डुण्डीं दण्डपाणिं च भैरवं वन्दे काशी गुहां गङ्गां भवानीं मर्डिकर्णिकाम् अयनं गुरुं भानुं ब्रह्म विष्णुमहेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकायार्थसिद्धये वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्याम्।